श्री ऋणहर्ता मंगलस्तोत्रम्। मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा। श्री हनुमत्स्वरमाला स्तोत्रम्। अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदतिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये। श्रीमारुति स्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते। नमस्ते रामदूताय कामरूपाय श्रीमते। मोहशोकविनाशाय सीताशोकविनाशिने। भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने। गतिनिर्जितवाताय लक्ष्मणप्राणदाय च। वनौकशां वरिष्ठाय वशिने वनवासिने। तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे। आञ्जनेयाय शूराय सुग्रीवसचिवाय ते। जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च। नेदिष्टाय प्रेतभूत पिशाचभयहारिणे। यातनानाशनायास्तु नमो मर्कटरूपिणे। यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते। महाबलाय वीराय चिरञ्जीविन उद्धृते। हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये। वलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक। यशो जयं च मे देहि शत्रून्नाशय नाशय। स्वाश्रितानां भयदं यः एवं स्तौति मारुतिं। हानिकुतो भवेत् तस्य सर्वत्र विजयी भवेत्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमाप्नोति यः परो धनदो युवा। श्री हनुमत्स्वरमाला स्तोत्रम्। अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम्। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवम्। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणम्। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांशसम्भूतं ईषणारहितं हरिं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये वलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिं हानि कुतो भवेत् तस्य सर्वत्र विजयी भवेत् मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि मम शेष
मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टु ददासि साम्राज्यं रुष्टु हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा। श्री हनुमत स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरं उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुति स्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये
वलिनामग्रगण्याय नमो नः पाहि मारुते। लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक। यशो जयं च मे देहि शत्रून्नाशय नाशय। स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिम्। हानि कुतो भवेत् तस्य सर्वत्र विजयी भवेत्। मङ्गलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि मम शेष मृण्माशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरञ्चि शक्रविष्णूनां मनुष्याणां तु कथा। मनुष्याणां तु का कथा। येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं। महतीं श्रियमवाप्नोति यः परो धनदो युवा। श्री हनुमत्स्वरमाला स्तोत्रम्। अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। आदित्यसदृशं बालम् अरुणोदयसम्भवं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। इंगितज्ञस्य रामस्य दूतकार्यपरायणं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ईश्वरांशसम्भूतं ईषणारहितं हरिं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उदतिक्रमणं वीरम् उदारचरितं विभुं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। रीलृत्यादिवर्णानाम् उच्चारणविधायकं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एधमानशरीरं तं राजमानमुखाकृतिं। नमामि रामदूतं तं सर्वकार्यार्थसिद्धये। एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं। नमामि रामदूतं तं
सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुति स्तोत्रम्। ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये वलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिं हानि कुतो भवेत् तस्य सर्वत्र विजयी भवेत् मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा। श्री हनुमत स्वरमाला स्तोत्रम्। अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालं
अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये वलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिं हानिकुतो भवेत्तस्य सर्वत्र विजयी भवेत् मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं
विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि मम शेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टु ददासि साम्राज्यं रुष्टु हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा श्री हनुमत स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुति स्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च
नेदिष्टाय प्रेतभूत पिशाच भयहारिणी यातनानाशनायास्तु नमो मर्कटरूपिणे यक्ष राक्षस शार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरंजीविन उद्धृते हारणे वज्रदेहाय चोल्लंघितमहाब्धये वलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिं हानि कुतो भवेत् तस्य सर्वत्र विजयी भवेत् मंगलो भूमिपुत्रस्य ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणी गर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृण्माशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्तवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा येन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमवाप्नोति यः परो धनदो युवा श्री हनुमत स्वरमाला स्तोत्रम् अंजनागर्भसम्भूतम् अग्निमित्रस्य पुत्रकम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये आदित्यसदृशं बालम् अरुणोदयसम्भवम् नमामि रामदूतं तं सर्वकार्यार्थसिद्धये इंगितज्ञस्य रामस्य दूतकार्यपरायणं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ईश्वरांशसम्भूतं ईषणारहितं हरिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उदतिक्रमणं वीरम् उदारचरितं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये उरुविगोत्थिता वृक्षा मुहूर्तं कविमन्वयुः नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋक्शाखाध्यायिनं शान्तं मृग्यमाणपदार्चितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये ऋकाराद्यक्षरोत्पत्ति ज्ञानपूरितमानसं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये रीलृत्यादिवर्णानाम् उच्चारणविधायकं
नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एधमानशरीरं तं राजमानमुखाकृतिं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये एक्ष्वाकुकुलवीरस्य रामस्य प्रियपात्रकं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औषधाद्रिसमानीत दिव्यौषधिसमन्वितं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये औत्सुक्यमात्रकालेन शत्रुक्षयकरं विभुं नमामि रामदूतं तं सर्वकार्यार्थसिद्धये श्रीमारुतिस्तोत्रम् ॐ नमो वायुपुत्राय भीमरूपाय धीमते नमस्ते रामदूताय कामरूपाय श्रीमते मोहशोकविनाशाय सीताशोकविनाशिने भग्नाशोकवनायास्तु दग्धलङ्काय वाग्मिने गतिनिर्जितवाताय लक्ष्मणप्राणदाय च वनौकशां वरिष्ठाय वशिने वनवासिने तत्त्वज्ञानसुधासिन्धु निमग्नाय महीयसे आञ्जनेयाय शूराय सुग्रीवसचिवाय ते जन्ममृत्युभयज्ञाय सर्वक्लेशहराय च नेदिष्टाय प्रेतभूत पिशाचभयहारिणे यातनानाशनायास्तु नमो मर्कटरूपिणे यक्षराक्षसशार्दूल सर्ववृश्चिकभृहृते महाबलाय वीराय चिरञ्जीविन उद्धृते हारणे वज्रदेहाय चोल्लङ्घितमहाब्धये वलिनामग्रगण्याय नमो नः पाहि मारुते लाभदोषे त्वमेवासु हनुमन् राक्षसान्तक यशो जयं च मे देहि शत्रून्नाशय नाशय स्वाश्रिता नाम भयदं यः एवं स्तौति मारुतिं हानि कुतो भवेत् तस्य सर्वत्र विजयी भवेत्।